अभिवादये अहमस्मि नारायणदत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ताप्रसारणे। तावत् आदौ प्रमुखाः वार्ताः। पहलगामक्षेत्रे जातम् आतङ्क्याक्रमणं जगतः नेतारः भृशं विनिन्दितवन्तः। संयुक्तराज्य अमेरिका, फ्रांस, इटली, जापान, ऑस्ट्रेलिया, जॉर्डन, इस्राएल देशानां राष्ट्राध्यक्षाः प्रधानमन्त्रिणं मोदिनं दूरभाषं विधाय आतङ्कवादं प्रतीकर्तुम् ऐक्यमतं प्रदर्शितवन्तः। स्थलसेनाध्यक्षः जनरल उपेन्द्र द्विवेदी इत्यसौ अद्य जम्मूकश्मीरम् उपेत्य शीर्षसैन्याधिकारिभिः समं कुर्यात् सुरक्षा समीक्षामन्त्रणां। सेनायाः 15 समूहेन समं गच्छेदसौ बैसरन् प्राङ्गणम्। आतंकवादस्य विरोधे संपूर्णे अपि देशे आक्रोशः। पहलगामक्षेत्रे जातस्य नरसंहारस्य विरोधे अद्य विश्व हिंदू परिषत् कुर्यात् प्रदर्शनम्। अखिल भारतीय वाणिज्यिक परिसंघेन अपि कृतं पिधानाह्वानम्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः द्विदिनात्मिकीं यात्राम् उद्दिश्य इटली देशं प्रति प्रस्थिता। वेटिकन सिटी इत्यत्र पोप फ्रांसिस इत्येतस्य राजकीयान्तिमसंस्कारे भवेत् सम्मिलिता असौ। अपि च ईरान देशेन समं परमाणुसन्धिविषये स्थितिपरिष्कारार्थं संयुक्तराज्य अमेरिका देशस्य बलम्। राष्ट्रपति ट्रम्प इत्यसौ उक्तवान् संयुक्तराज्य अमेरिकावासिनां जीवनरक्षायै अहं प्रतिबद्धः इति। साम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमंत्री नरेंद्र मोदी जम्मूकश्मीरस्य पहलगामक्षेत्रे निर्दोषनागरिकान् लक्ष्यीकृत्य कृतम् आक्रमणं विरुध्य कठोरकार्याचरणार्थम् आहूतवान्। प्रधानमंत्री उक्तवान् यत् सकलः अपि देशः दुःखकाले एतस्मिन् पीडितपरिवारैः समं तिष्ठति। असौ सबलम् उक्तवान् यत् आक्रमणे संलिप्तेभ्यः कल्पनातीतः दण्डः प्रदास्यते। ये हमला सिर्फ निहत्थे पर्यटकों पर नहीं हुआ है, देश के दुश्मनों ने भारत की आत्मा पर हमला करने का दुस्साहस किया है। मैं बहुत स्पष्ट शब्दों में कहना चाहता हूं, जिन्होंने ये हमला किया है उन आतंकियों को और इस हमले की साजिश रचने वालों को उनकी कल्पना से भी बड़ी सजा मिलेगी। सजा मिलकर के रहेगी। अब आतंकियों की बची खुची जमीन को भी मिट्टी में मिलाने का समय आ गया है। 140 करोड़ भारतीयों की इच्छा शक्ति अब आतंकी आकाओं की कमर तोड़ कर रहेगी। प्रधानमंत्री नरेंद्र मोदी बिहार राज्ये एकं कार्यक्रमं सम्बोधयन् विभिन्नदेशानां राष्ट्राध्यक्षान् प्रति आभारं व्यक्तवान्। ये हि कठिने काले एतस्मिन् भारतं समर्थयन्ति। इतः पूर्वं प्रधानमंत्री नरेंद्र मोदी आतङ्क्याक्रमणे निधनं गतेभ्यः मौनं सन्धार्य श्रद्धाञ्जलिम् अर्पितवान्। मृतकपरिवारान् प्रति स्वीयां शोकसंवेदनां च प्रकटितवान्। प्रधानमंत्री नरेंद्र मोदी गतदिने बिहार राज्यस्य मधुबनी स्थले राष्ट्रीय पंचायती राज दिवसावसरे आयोजिते एकस्मिन् कार्यक्रमे सहभागितां कृतवान्। अत्र प्रधानमंत्री उत्कृष्टप्रदर्शकेभ्यः पंचायतेभ्यः मान्यता प्रदानाय तेषां प्रोत्साहनाय च राष्ट्रीय पंचायत पुरस्कारान् अपि प्रदत्तवान्। असौ प्रतिपादितवान् यत् भारतस्य ग्रामाणां विकासेन एव भारतस्य द्रुतगत्या विकासः सम्भवति इति।
प्रधानमंत्री नरेंद्र मोदी मुंबई महानगरस्थे बॉम्बे प्रदर्शनी केन्द्रे आयोजिते ऐषमः इंडिया स्टील इत्याख्ये अन्ताराष्ट्रीये अयस्क कार्यक्रमे सहभागितां वहितवान्। अत्रान्तरे प्रधानमंत्री दृश्यश्रव्यप्रणालिकया कार्यक्रमं सम्बोधयन् प्रतिपादितवान् यत् अयस्कोद्योगः अनेकेषां क्षेत्राणां विकासस्य मूलाधारः अस्ति। अतः प्रशासनस्य अयस्कोद्योगाय सुविचारिताः नीतयः न केवलम् एतत् क्षेत्रं नवोत्कर्षतां प्रापयन्ति, प्रत्युत एतेन सम्बद्धाः अन्योद्योगाः अपि व्यापकं लाभं प्राप्नुवन्ति, येन सबलं समग्रार्थिकप्रगतिः जायते। स्टील कितने ही सेक्टर्स की ग्रोथ का प्राइमरी कंपोनेंट है, इसलिए स्टील इंडस्ट्री के लिए सरकार की नीतियां भारत की दूसरी कई इंडस्ट्रीज को ग्लोबली कॉम्पिटिटिव बनाने में अहम रोल अदा कर रही है। हमारा मैन्युफैक्चरिंग सेक्टर, कंस्ट्रक्शन, मशीनरी और ऑटोमोटिव सेक्टर, आज इन सबको भारतीय स्टील इंडस्ट्री से शक्ति मिल रही है। इस बार बजट में हमारी सरकार ने मेक इन इंडिया को गति देने के लिए नेशनल मैन्युफैक्चरिंग मिशन की भी घोषणा की है। ये मिशन स्मॉल, मीडियम और लार्ज सभी इंडस्ट्रीज के लिए है। नेशनल मैन्युफैक्चरिंग मिशन भी हमारी स्टील इंडस्ट्री के लिए नए अवसर खोलेगा। नवदिल्लीस्थे विदेश मन्त्रालयीये कार्यालये विभिन्नदेशानां राजनयसम्बद्धैः अधिकार्यादिभिः सह समुपवेशनम् आयोजितम् अभवत्। अत्र समुपवेशने जम्मूकश्मीरवर्ति पहलगाम क्षेत्रे जातस्य आतङ्क्याक्रमणस्य विषये तावत् चर्चा जाता। एतस्मिन् च आतङ्क्याक्रमणे पाकिस्तानकृत्यानां प्रमाणं भारतेन विभिन्नदेशानां राजनयसम्बद्धानाम् अधिकार्यादीनां समक्षं प्रस्तुतीकृतम्। भारत प्रशासनेन पाकिस्तानस्य नागरिकेभ्यः सीमापारपत्रपरा सेवा तत्कालप्रभावेण स्थगिता अस्ति। पहलगामक्षेत्रे आतङ्क्याक्रमणानन्तरं सुरक्षाकार्यसम्बद्धया केन्द्रीयमन्त्रिमण्डलसमित्या गृहीतानां निर्णयानां प्रसङ्गे एव निर्देशः एषः निर्गतः अस्ति। विदेशमन्त्रालयस्य प्रवक्ता रणधीर जायसवालः एक्स इत्याख्य सामाजिकान्तर्जालमाध्यमेन एतत् संसूचितवान्। तेन ज्ञापितं यत् भारतेन पाकिस्तान नागरिकेभ्यः प्रदत्ताः सीमापारपत्रपरा सेवा ऐषमः एप्रिल मासस्य 27 दिनाङ्कात् निरस्तीक्रियते इति। यद्यपि चिकित्सासम्बद्धा सीमापारपत्रपरा सेवा अपि ऐषमः एप्रिल मासस्य एव 29 दिनाङ्कं यावत् एव वैधत्वं भजेत। एवं ततः पूर्वमेव सर्वे अपि पाकिस्तानस्य नागरिकाः भारतात् बहिः गच्छन्तु इति स्पष्टतः सन्दिष्टमस्ति। एतदतिरिच्य भारतीयनागरिकाः पाकिस्तानदेशं प्रति गमनं परिहरन्तु इति भारतप्रशासनपक्षतः काठोर्येण परामृष्टमस्ति। अथ ये अपि भारतीयाः सम्प्रति पाकिस्तानदेशे सन्ति ते शीघ्रमेव भारतं प्रति प्रत्यागन्तुं प्रार्थिताः अपि। संयुक्तराज्य अमेरिकादेशः जम्मूकश्मीरे जातं कुत्सितम् आतङ्क्याक्रमणं विनिन्दितवान्। संयुक्तराज्य अमेरिकादेशस्य राष्ट्रपतिः डोनाल्ड ट्रम्प इत्यसौ प्रधानमन्त्रिणा नरेन्द्रमोदिना समं दूरभाषं कृत्वा आतङ्क्याक्रमणम् आलक्ष्य दुःखं प्रकटितवान्। पीडिताञ्च प्रति स्वीयां संवेदनाम् अपि प्रकाशितवान्। तावत् संयुक्तराज्य अमेरिकादेशस्य विदेशविभागीया प्रवक्त्री टैमी ब्रूस इत्येषा उक्तवती यत् राष्ट्रपतिः ट्रम्प इत्यसौ अथ विदेशमन्त्री मार्को रूबियो इत्यसौ च स्पष्टं प्रतिपादितवन्तौ यत् संयुक्तराज्य अमेरिकादेशः भारतेन समं तिष्ठति अथ आतङ्कवादिनां कुत्सितम् आक्रमणमेतत् विनिन्दति इति। Now on to the terrorist attacks in Pahalgam. As President Trump and Secretary Rubio have made clear, the United States stands with India, strongly condemns all acts of terrorism. We pray for the lives of those lost and for the recovery of the injured and call for the perpetrators of this heinous act to be brought to justice. तत्रैव जम्मूकश्मीरस्य पहलगामक्षेत्रे जातम् आक्रमणं ब्रिटेनदेशे भारतस्य उच्चायुक्तः विक्रम दोराईस्वामी इत्येषः निन्दितवान्। असौ उक्तवान् यत् धार्मिकाभिज्ञानपुरस्सरं पर्यटकाः हताः यद् नूनं धिगास्पदम्। जम्मूकश्मीरे प्रवर्तमानस्य सामान्यीकरणस्य शैथिल्यार्थम् एषः समग्रः अपि प्रयासः जातः इति विशेषः इति तेन प्रतिपादितम्।
संयुक्तराज्य अमेरिकादेशस्य राष्ट्रपतिः डोनाल्ड ट्रम्प इत्यसौ ईरानदेशेन समं परमाणुसन्धिविषये स्थितिपरिष्कारपरकवार्तायै बलं प्रदत्तवान्। ट्रम्प इत्यसौ उक्तवान् यत् सन्धिविषये संयुक्तराज्यामेरिकादेशः समुचितरीत्या समाचरति इति। तेन उक्तं यत् अस्माकं निर्णयैः अनेकेषां जीवनरक्षणं सम्भवम्। इतः पूर्वं संयुक्तराज्यामेरिकीयः राष्ट्रपतिः डोनाल्ड ट्रम्प इत्यसौ ईरानदेशं सतर्जनम् उक्तवान् यत् नवे परमाणुसन्धिविषये ईरानदेशः असहमतिं प्रकटयति चेत् गम्भीरपरिणामाः भविष्यन्ति इति। भारतीय सेना प्रमुखः जनरल उपेन्द्र द्विवेदी इत्यसौ अद्य जम्मू कश्मीरम् उपेत्य शीर्षसैन्याधिकारिभिः समं सुरक्षा समीक्षा मन्त्रणां कुर्यात्। अत्रान्तरे असौ श्रीनगरस्य अथ अन्येषां संवेदनशीलस्थलानां निरीक्षणमपि कुर्यात्। तत्र जायमानस्य अन्वेषण अभियानस्य कार्याचरणस्य च स्थितेः सह तत्र विशेषतः समीक्षणं कर्तुं गच्छति। राष्ट्रपति पदासीना द्रौपदी मुर्मुः द्विदिनात्मिकीं यात्रामुद्दिश्य इटली देशं प्रति प्रस्थिता। असौ तत्र वेटिकन सिटी इत्यत्र पोप फ्रांसिस इत्येतस्य राजकीय अन्तिमसंस्कारे सम्मिलिता भवेत्। सहैव राष्ट्रपतिः तत्र पोप फ्रांसिस इत्येतस्य निधने शोकसंवेदनां प्रकाशयिष्यति। सूचनानुसारं पोप फ्रांसिस इत्येतस्य अन्तिमसंस्कारे 30,000 विदेशी प्रतिनिधिमण्डलं सम्मिलितं भविष्यति। तावत् संयुक्तराज्य अमेरिका, फ्रांस, जर्मनी, रशिया, यूक्रेन देशान् समेत्य अनेके शीर्षनेतारः अपि पोप फ्रांसिस इत्येतस्य अन्तिमसंस्कारे सम्मिलिताः भविष्यन्ति। सूचना प्रसारण मन्त्रालयस्य अनुसारं पाकिस्तानस्य अभिनेतुः फवाद खान इत्येतस्य चलच्चित्रम् अबीर गुलाल इति देशस्य चलच्चित्रगृहेषु प्रदर्शितं न भवितुमर्हति इति स्पष्टतः ख्यापितमस्ति। जम्मूकश्मीरस्य पहलगाम क्षेत्रे जातात् आतङ्क्याक्रमणात् पश्चात् निर्णयविशेषः एषः जातः अस्ति। यद्यपि अबीर गुलाल इत्याख्ये चलच्चित्रे प्रतिबन्धस्य सूचनायाः परं जम्मूकश्मीरस्य पहलगामक्षेत्रीयम् आतङ्कवादिभिः विहितस्य आक्रमणस्य निन्दाम् अभिनेता फवाद खान इत्यसौ कृतवान्। सहैव अभिनेत्री वाणी कपूर इत्यसौ अपि आतङ्क्याक्रमणमेतत् अत्यन्तं दुःखदम् इति निरूपितवती। प्रतिष्ठितं चलच्चित्रनिर्माणपरं संस्थानद्वयं नाम पुणेस्थं FTII इति अथ कोलकातास्थं SRFTI इति मानदविश्वविद्यालयत्वेन ख्यापितमस्ति। शिक्षामन्त्रालयेन एतस्मिन् विषये विज्ञापितं। पुणेस्थं FTII इति अथ कोलकातास्थं SRFTI इत्येतत् संस्थानद्वयं वस्तुतः विश्वविद्यालयायोगस्य अनुशंसायाः पश्चात् मानदविश्वविद्यालयत्वेन अधिसूचितं भविष्यति। एवं साम्प्रतम् एताभ्यां संस्थानाभ्यां प्रमाणपत्रपरम् उपाधिं समेत्य विद्यावारिधिरूपोपाधिप्रदानस्य अपि अधिकारः अवाप्तः अस्ति। केन्द्रीय शिक्षामन्त्री धर्मेन्द्र प्रधानः संस्थानद्वयम् एतत् विशेषतः वर्धापितवान्। एप्रिल मासस्य 30तमदिनाङ्कतः नाम अक्षयतृतीयातिथितः चतुर्धामयात्रानुष्ठानं समारब्धं भवेत्। वस्तुतः एप्रिल मासस्य 30 दिनाङ्कतः यमुनोत्रीधाम्नः द्वारं समुद्घाटितं भविष्यति। तस्मिन्नेव दिने श्रद्धालुभ्यः गङ्गोत्रीधामद्वारमपि उद्घाटितं स्यात्। बद्रीनाथ केदारनाथ मन्दिर समित्यनुसारेण केदारनाथधाम्नः द्वारं मे मासस्य 2 दिनाङ्के अथ बद्रीनाथधामद्वारं मे मासस्य 4 दिनाङ्के उद्घाटिते भविष्यतः। श्रद्धालुजनानां सुरक्षां सौविध्यं च सर्वतः सुनिश्चेतुं सज्जता तावत् एतेषु दिवसेषु प्रचलति। उत्तराखण्डस्य मुख्यमन्त्री पुष्कर सिंह धामी इत्यसौ राज्यस्य अर्थव्यवस्थार्थं चतुर्धामयात्रायाः अतिशयमहत्त्वं प्रतिपादयन् प्रशासनं सुरक्षितरूपेण सुचारुतया च चतुर्धामयात्राक्रमम् एतं सम्पादयितुं पूर्णतः प्रतिबद्धमस्ति इति निरूपितवान्। ओलिम्पिक क्रीडा समायोजने 24,100 पश्चात् क्रिकेट क्रीडायाः पुनरावर्तनं जायेत। एतदर्थं संयुक्तराज्य अमेरिकादेशस्य दक्षिणवर्ति कैलिफोर्निया क्षेत्रीये पोमोना नगरे अस्थायी प्रकृतिकं क्रीडाङ्गणं विनिर्मितं भवेत्। वस्तुतः एतदेव क्रीडाङ्गणम् एतस्याः क्रीडायाः आयोजनस्थलत्वं भजेत। 28,200 भविष्यमाणस्य ओलिम्पिक समायोजनस्य लॉस एञ्जलिस् इत्येतेन सम्बद्धा समितिः एतस्मिन् विषये अचिरादेव उद्घुष्टवती। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।